शिवै शृङ्गारार्ध्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिं सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्मानि दधति पुराम्बे तुश्चित्त प्रशमरस विद्रावणफले इमे नेत्रे गोत्रा दरपति कुलोत्तम सकलिके तवाकर्णाकृष्ट स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिण हरिरुद्रानुपरतान् रजः सत्त्वं बिभ्रत् तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपति पराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दश्यो नो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां लयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशुन्यचकिता निलीयन्ते तोये नियतमनिमेषाश्च परिकाः इयं च श्रीर्बद्धा चेदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्रागीयस्या दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः करालं ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्दानदिशनाम् सुरद्गण्डा भोगा प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरतं यमारुह्य दृह्या तव निरतमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी पिबन्ध्यः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघा चलितशिरसः कुण्डलगनो जनत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशः तुहिन गिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायाः तव सुदतिदन्तच्छुचिमुखं। छदरुचे प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागाधरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति सच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युः गुणगणकथाम्रीडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृशदच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्रैः कवचिभिः निवृत्तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः। विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वया रब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथं कारं ब्रूमः तव चुबुकमौपम्यरहितं भुजाश्लेषान्नित्यं पुरदमैथुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं स्वतश्वेताकालागरु बहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धा प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवा त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिज भवस्तौति वदनैः न केभ्यः सन्त्रस्यन् प्रथममतनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्भासाम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचनं समं देवि स्कन्दा द्विपवदनपीतं स्तनयुगं तवेदं नक्केदं हरतु सततं प्रस्नुतमुखं यदा लोक्याशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावध्यापि विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्भे रमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्ता मणिभिरमलां हारलतिकां कुचाभोगो बिम्बा अधररुचिभिरन्धस्य बलितां प्रतापव्यामिश्रां पुरदमैधुः ते तव सन्न्यं मन्ये धरणिधर कन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमणीयः कवयिता हरक्रोधज्वाला वलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्तौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति। यदेतत् कालिन्दी तनुतरतरङ्गाकृति शिवे ऋषे मध्ये किञ्चित् तव जननि यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तर्गतं तनूभूतं व्योमा प्रविशदि वनाभिं कुहरिणीं शिरो गङ्गावर्तः सनमुकुलरोमावलिलता कलावालङ्कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्भारं सिद्धेः गिरिशनयनानां विजयते। निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तृट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये। कुचौ सद्यस्विद्या तटघटितकूर्पासविधुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमितिव लग्नं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवली वल्लिभिरिवा। गुरुत्वं विस्तारं क्षितिधरपथि पार्वति निजात् नितम्बादाच्छिद्या त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि। पराजितुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिको बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नकाग्रच्छद्मानः सुरमकुटशानैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः चिरसि दयया देहि चरणौ ययोपाध्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक् कवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्कीलितरवे। मृषा कृत्वा गोत्रा स्खलनमतपैलक्षणमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वानैः किलिकिलितमीशानरिपुणा। हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ परं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किं पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशदिदयमानेन मनसा न कैर्नाकश्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तिभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ। ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तभकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणश्चरणताम्। पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवः सच्छाया कपटघटितप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम्। अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्क कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम्। अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते। पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानाम सुलभा तथा ह्येते नीताः शतमखमुखा सिद्धिमतुलां तव द्वारोपान्ता स्थितिभिरनिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पथिकैरपि धनैः महादेवं हित्वा तव सति सती नाम चिरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः। गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमधृतनयां तुरीया कापि त्वं दुरधिगमनिस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काली मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरण निर्णेजनजलं प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसताम्। सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रथे पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव शपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्भाभिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम्। इति श्रीशङ्कराचार्य विरचित सौन्दर्यलहरी मुख्यस्तोत्रं सम्पूर्णम्। श्रीमात्रे नमः।